अद शुक्लयजुर्वेदीय काण्वशाः बृहदारण्यक उपनिषत् प्रथमकाण्डं मधुकाण्डं द्वितीयोऽध्यायं ब्रह्मविद्याप्रकरणं द्वितीयब्राह्मणं शिशुब्राह्मणम्। ओं नमो ब्रह्मादिभ्यो ब्रह्मविद्या संवृताय कर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वो वप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ओं श्री गुरुभ्यो नमः। हरिः ओं। यः वै शिशुं साधानं सम्प्रत्याधानं सस्तूणं सधामं वेद सप्तः द्विषितः भ्रातृव्यान् अवरुणद्धि अयं वाव शिशुरोऽयं मध्यमः प्राणः तस्य इदम् एव आधानम् इदं प्रत्याधानं प्राणः स्थूणा अन्नं धाम। तम् एताः सप्त अक्षितया उपतिष्ठन्ते तद्ध्या इमा अक्षन् लोहिन्यः राजयः ताभिः एनं रुद्रः अन्वायत्तः अध या अक्षन् या आपः ताभिः पर्जन्यः या कनीनिका तया आदित्यः यत्कृष्णं तेन अग्निः यत्शुक्लं तेन इन्द्रः अधरया एनं वर्तन्या पृथिवी अन्वायत्ता द्यौः उत्तरया न अस्य अन्नं क्षीयते य एवं वेद तदप्येष श्लोको भवति। अर्वाङ्बिलचमसः ऊर्ध्वबुध्नयः तस्मिन् यशः निहितं विश्वरूपं तस्या सद ऋषयः सप्ततीरे वाक् अष्टमी ब्रह्मणा संविधान इति। अर्वाङ्बिलचमसः ऊर्ध्वबुध्नः इति इदं तच्छिरः एषः हि अर्वाङ्बिलः चमसः ऊर्ध्वबुध्नः तस्मिन् यशः निहितं विश्वरूपम् इति। प्राणा वै यशः विश्वरूपं प्राणान् एतात् आह तस्या सदऋषयः सप्ततीरे इति। प्राणा वा ऋषयः प्राणान् एतात् आह वाक् अष्टमी ब्रह्मणा संविधान इति। वाक् यत् अष्टमी ब्रह्मणा संवित्ते। इमा एव गोधम भारद्वाजो अयमेव गोधमः अयं भरद्वाजः। इमा एव विश्वामित्र जमदग्निः अयमेव विश्वामित्रः अयं जमदग्निः। इमा एव वसिष्ठः कश्यपाः अयमेव वसिष्ठः अयं कश्यपः। वाक् एव अत्रिः वाजा हि अन्नम् अध्यते अत्तिः ह वै नामः ह वै एतद् अत्रिः इति। सर्वस्य अत्ता भवति सर्वम् अस्य अन्नं भवति य एवं वेद। द्वितीय ब्राह्मणं शिशुब्राह्मणं समाप्तम्। ओं नमः परमर्षिभ्यो नमः परमर्षिभ्यो नमः परमर्षिभ्यः।